अथ श्रीऋणमोचनमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः, स्थिराशनो महाकायः सर्वकर्मविरोधकः, लोहितो लोहिताक्षश्च सामगानां कृपाकरः, धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः, अङ्गारको यमश्चैव सर्वरोगापहारकः, वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं, कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः, न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल, त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋणारोगादिदारिद्र्यं ये चान्येरपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा, तेन त्वं सर्वशत्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः, ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं, महती श्रियमवाप्नोति रपरो धनदो युवा। ॐ क्रां क्रीं क्रों सः भौमाय नमः इति श्रीऋणमोचनमङ्गलस्तोत्रम्। तत्सद्भौमार्पणमस्तु।